मनोष्मणि स्थिरम् अभ्यासयोगेन ततः मां विच्छाप्तुं धनञ्जय अभ्यासेऽपि समर्थोऽसि मत्कर्म परमो भव तदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतदप्यसिद्धोऽसि कर्तुमध्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुर्यादात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागः त्यागात् शान्तिरनन्तरम् अग्निरेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखाक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः पर्यपितमो बुद्धिः यो मद्भक्तः स मे प्रियः यस्मान्नो विद्यते लोकः लोकान्नो विद्यते च यशामैषभयोत्तेकैः मुक्तो यः स च मे प्रियः अनपेक्षस्तु चेदक्षः उदासीनो तत्त्वतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेषी न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यः स मे प्रियः समशक्तौ च मित्रेषा तथा मानापमानयोः शीतोष्णसुखदुःखेषु समस्सङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिः भक्तिमान् मे प्रियो नरः एतु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धानामत्परमाः भक्तास्तेऽतीव मे प्रियाः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां भक्तियोगो नाम द्वादशोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः అని బ్రేక్ కదా తమ్ముడు వచ్చింది తీసుకో ఓం శ్రీ పరమాత్మనే నమః त्रयोदशोऽध्यायः क्षेत्रक्षेत्रज्ञविभागयोगः अर्जुनोवाच प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञमेव च एतद्वेदितुमिच्छामि